अभिवादये, अहमस्मि लता। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ प्रमुखाः वार्ताः। पञ्चदेशानां यात्रायाः चतुर्थे चरणे ब्राजील देशं प्राप्तवान् प्रधानमन्त्री नरेन्द्र मोदी। रियो डी जेनेरो स्थले प्रधानमन्त्रिणः समाचरितं भव्यं स्वागतम्। भारतीय समुदाये महान् उत्साहः दृष्टिं गतः। तावत् प्रधानमन्त्री नरेन्द्र मोदी ब्राजील देशे आयोज्यमाने सप्तदशे ब्रिक्स शिखर सम्मेलने कुर्यात् सहभागिताम्। प्रधानमन्त्री नरेन्द्र मोदी अर्जेंटीना देशस्य राष्ट्रपतिना समं कृतवान् प्रतिनिधिमण्डलस्तरीयां वार्तां। देशद्वयेन वाणिज्यान्तरिक्ष स्वास्थ्यौषध समेतेषु अनेकेषु क्षेत्रेषु सहयोग संवर्धनाय बलं प्रदत्तम्। ट्रम्प इत्यनेन समं जायमाने संघर्षमध्ये एलन मस्क इत्येषः नवराजनीतिकदलस्य कृतवान् घोषणाम्। उक्तवान् अमेरिका पार्टी इत्येतस्मात् दो पार्टीति प्रक्रियया अवाप्स्यते मुक्तिः। संयुक्तराज्य अमेरिका देशस्य टेक्सास स्थले जलौघकारणेन 32 जनानां मृत्युः। मृतकेषु 14 बालाः सम्मिलिताः। इदानीमपि नैके जनाः तत्र विलुप्ताः। प्रधानमन्त्री नरेन्द्र मोदी तत्र जनधनहानिमालक्ष्य प्रकटितवान् दुःखम्। क्रीडावार्तायां तावत् बर्मिंघम निकष क्रिकेट स्पर्धायाः अन्तिमे दिने इंग्लैंड दलं विरुध्य विजयाय भारतम् अस्ति निकटम्। इंग्लैंड दलेन 8,600 धावनाङ्कानां लक्ष्यम् अनुसरता 3 क्रीडकाः बहिः भूताः। इंग्लैंड दलं विजयाय 36,500 धावनाङ्कान् अपेक्षते। इदानीं वार्ताः विस्तरेण। प्रधानमन्त्री नरेन्द्र मोदी पञ्चदेशानां यात्रायाः चतुर्थे चरणे ब्राजील देशस्य राजधानीं रियो डी जेनेरो नगरीं प्राप्तवान्। ध्येयमस्ति यत् प्रधानमन्त्री नरेन्द्र मोदी रियो डी जेनेरो इत्यत्र समायोज्यमाने सप्तदशे ब्रिक्स इति शिखरसम्मेलने सहभागं कुर्यात्। अनेन सहैव सम्मेलनात् पृथक् प्रधानमन्त्री तत्र नैकेषां देशानां नेतृभिः समं द्विपक्षीयां वार्तामपि समाचरेत्। तदनु असौ राजकीययात्रार्थं ब्रासीलिया इत्यत्र अपि गच्छेत्। कस्यापि भारतीय प्रधानमन्त्रिणः 57 वर्षाणाम् अनन्तरम् इयं प्रथमा राजकीययात्रा अस्ति। अतः प्रधानमन्त्रिणः एषा राजकीययात्रा अतिमहत्त्वपूर्णा कथ्यते। प्रधानमन्त्री नरेन्द्र मोदी यदा ब्राजील देशस्य रियो डी जेनेरो नगरं प्राप्तवान् तदा बृहत् संख्यायाम् उपस्थिताः भारतीयाः जनाः तदीयं भव्यं स्वागतं कृतवन्तः। अत्रावसरे वाद्ययन्त्राणां ध्वनिना वातावरणं गुञ्जितं सञ्जातम्। तत्रैव प्रधानमन्त्री नरेन्द्र मोदी यदा वसतिगृहं प्राप्तवान् तत्र ऑपरेशन सिन्दूर इत्येतस्मिन् अभियाने भारतीयकलाकारैः एका मनमोहकप्रस्तुतिः प्रदर्शिता, यस्य प्रशंसा प्रधानमन्त्रिणा तत्र कृता। इतः प्राक् अर्जेंटीना देशस्य यात्रायां गतः प्रधानमन्त्री नरेन्द्र मोदी तत्रत्येन राष्ट्रपतिना हेवियर मिले इत्येतेन समं प्रतिनिधिमण्डलस्तरीयां वार्तां कृतवान्। अत्रान्तरे उभौ अपि देशौ वाणिज्यान्तरिक्ष स्वास्थ्यौषधक्षेत्राणि समेत्य अन्येषु अपि क्षेत्रेषु सहयोगसंवर्धनाय चर्चां कृतवन्तौ।
ध्येयं यत् नेतृद्वयमध्ये एषा मन्त्रणा तत्रत्ये प्रेसिडेन्शियल् पैलेस कासा रोसादा इत्यत्र समाचरिता। तत्रैव इतः पूर्वम् अर्जेन्टीना देशस्य यात्रावधौ प्रधानमन्त्रिणे नरेन्द्रमोदी वर्याय ब्यूनस् आयर्स इत्येतस्य नगरस्य प्राशासनिक प्रमुखः जॉर्ज मैक्री इत्येषः ब्यूनस् आयर्स इत्येतस्य स्थलस्य कुञ्चिकां प्रदत्तवान्। एतत् सम्माननं सम्प्राप्य प्रधानमन्त्री नरेन्द्रमोदी स्वीयानुभवं प्रकटयन् उक्तवान् यत् असौ एतत् सम्माननं प्राप्य गौरवान्वितम् अनुभवति। ततः परं प्रधानमन्त्री नरेन्द्रमोदी ब्यूनस् आयर्स इत्यत्र स्थले निर्मितायां महात्मगान्धेः प्रतिमायां श्रद्धाञ्जलिमपि समर्पितवान्। तत्रैव प्रधानमन्त्री मोदी शान्तिनिकेतनस्य संस्थापकस्य गुरुदेव रवीन्द्रनाथ टैगोर वर्यस्य प्रतिमायां श्रद्धाञ्जलिं समर्पितवान्। गुरुदेवस्य रवीन्द्रनाथ टैगोर वर्यस्य एषा प्रतिमा अर्जेन्टीना देशस्य राजधान्यां ब्यूनस् आयर्स इत्यत्र नगरे स्थापिता अस्ति। ध्येयं यत् गुरुदेवः टैगोर वर्यः गतशताब्द्याः 24तमे वर्षे अर्जेन्टीना देशस्य यात्रां कृतवान् आसीत्। अर्जेन्टीना देशस्य वास्तव्येषु विशेषतः विदुषां छात्राणां च मनसि विशेषप्रभावं प्रकाशितवान् आसीत्। प्रधानमन्त्री नरेन्द्र मोदी एक्स इत्याख्ये सामाजिके सञ्जालपटले लिखितवान् यत् वयं भारतस्य इतिहासे संस्कृतौ च गुरुदेव टैगोर वर्यस्य योगदानमालक्ष्य गर्वम् अनुभवामः। अधिगमशिक्षणयोः तदीयाः विचाराः अतीव प्रेरकाः सन्ति। अपरत्र केन्द्रीय वित्तमन्त्रिपदासीना निर्मला सीतारमणवर्या ब्राजील देशस्य एव रियो डी जेनेरो इत्यत्र रशिया देशस्य वित्तमन्त्रिणा सह अपि मन्त्रणां समाचरितवती। उभौ वित्तमन्त्रिणौ भारत रशिया देशयोः दीर्घकालिकसहभागितायां संवादं कृतवन्तौ। अत्रान्तरे उभौ पक्षौ वित्तीयसहयोगेन सह द्विपक्षीयसहयोगस्य अपि विभिन्नेषु प्रसङ्गेषु चर्चां साधितवन्तौ। एतेन सहैव केन्द्रीय वित्तमन्त्रिपदासीना निर्मला सीतारमणवर्या ब्राजील देशस्य रियो डी जेनेरो नगरे ब्राजील देशस्य वित्तमन्त्रिणं मिलितवती। ब्रिक्स समूहस्य वित्तमन्त्रिणाम् अथ केन्द्रीय बैंक प्रमुखानाम् उपवेशनात् पृथक् समाचरिते एतस्मिन् मेलनावधौ उभौ नेतारौ ग्लोबल साउथ इत्येतस्य प्रबलीकरणे अथ क्षेत्रीय वैश्विकमञ्चेषु पारस्परिकहितानां विविधेषु प्रकरणेषु चर्चां कृतवन्तौ। अत्रान्तरे वित्तमन्त्रिपदासीना निर्मला सीतारमणः उक्तवती यत् भारतं ब्राजील देशेन निर्धारितानां लक्ष्याणां प्राथमिकतानां च समर्थनं करोति इति। लोकसभाध्यक्षः ओम बिर्ला इत्येषः दिल्ल्यां गतदिने इनोवेटिव फिजिशियन्स् फोरम इत्येतस्य ऐषमः 7तम वार्षिकान्ताराष्ट्रियसम्मेलनस्य IPF मेडिकॉन इत्येतस्य उद्घाटनं कृतवान्। एतस्मिन् सम्मेलने नेपाल, श्रीलंका, मलेशिया, ब्रिटेन देशानां च चिकित्सकीयप्रतिनिधयः सहभागितां समाचरितवन्तः। दिल्ली विश्वविद्यालयस्य रामजस महाविद्यालये गतदिने दिल्ली प्रान्तस्य राष्ट्रसेविका समिति मेधाविनी सिन्धु सृजन इत्यनेन अथ शरण्या इत्याख्येन च राष्ट्रसेविका समितेः स्थापिकायाः आद्यसञ्चालिकायाः लक्ष्मीबाई केल्कर वर्यायाः अवतरणदिवसस्य उपलक्ष्ये सङ्कल्पदिवससमारोहः आयोजितः गतः। अत्रावसरे मेधाविनी वार्षिकविशेषाङ्कपत्रिकायाः अथ विकासगाथापुस्तकस्य विमोचनमपि जातम्। संयुक्तराज्यामेरिका देशस्य टेक्सास् स्थले जलौघकारणेन 32 जनानां तत्र मृत्युः जाता। मृतकेषु तत्र 14 बालाः सम्मिलिताः सन्ति। इदानीमपि नैके जनाः विलुप्ताः सूच्यन्ते तावत् प्रधानमन्त्री नरेन्द्र मोदी जनधनहानिमालक्ष्य तत्र प्रकटितवान् शोकम्। नेपाल देशस्य काठमाण्डु नगरे नातिचिरमेव विश्वसंस्कृतसम्मेलनं समायोजितं गतं, यत्र देशविदेशतः विद्वांसः संस्कृतानुरागिणः च समागताः। तावत् संयुक्तराज्यामेरिका देशस्य कैलिफोर्निया विश्वविद्यालयात् समागतेन वरिष्ठाचार्येण प्रोफेसर अनिल मुद्रा इत्यनेन समं संवादं कृतवान् अस्माकं वार्ताहरः डॉ नारायण दत्त मिश्रः। अवलोकयन्तु।
अखिले अपि संसारे संस्कृतस्य प्रसारः दरीदृश्यते। तत्रैव नाम USA इत्यत्र संयुक्तराज्य अमेरिकादेशे तत्र यूनिवर्सिटी ऑफ कैलिफोर्निया इत्यत्र अपि संस्कृतस्य अध्यापनं कथं प्रचलति इति तावत् वयम् अवगच्छामः। तत्रत्यः एव कश्चन अध्यापकः अस्ति, प्राध्यापकः अस्ति, प्रोफेसर् अनिल मुन्द्रा, तेन सह संवादं विधाय। नमस्कारः महोदय। नमस्कारः। तत्र यूनिवर्सिटी ऑफ कैलिफोर्निया इत्यत्र संस्कृतस्य अध्यापनं नाम प्रचलति, तत्र कः विशेषः? तत्र नानाविशेषाः सन्ति। अहं जैनदर्शनं विशिष्टं पाठयामि. So we teach, we read Sanskrit, we read many texts in Sanskrit. We have 3 faculty members who are scholars of Sanskrit in our Department of Religious Studies in the University of California, Santa Barbara in the United States. One faculty member teaches Vedas and Hindu Bhakti. One teaches Bauddha Darshana, and I teach Jaina Darshana. कति तत्र छात्राः सन्ति संस्कृतस्य अध्ययनार्थं? 10 छात्राः। अत्र नाम विश्वसंस्कृतसम्मेलनादिषु अपि ते प्रतिभागं कुर्वन्ति, यथा भवन्तः अत्र समागताः। कः अनुभवः आप्तः विशिष्टः? It was very good to hear Sanskrit pundits who are able to speak Sanskrit and give discourses and have debates in Sanskrit. This is something that we don't have in the US. We only read and translate the texts into English. So it was very nice to see the traditional Sanskrit learning here. एवं वस्तुतः अत्र अनेके वैदेशिकाः भारतीयमूलस्य येपि सन्ति, तेपि अत्र आगत्य नाम वैश्विके संस्कृतसम्मेलने आगत्य अथवा नाम समस्ते अपि संसारे यदापि तत्र संस्कृतकार्यक्रमाः यदा भवन्ति तत्र आगत्य नूनं संस्कृतस्य सम्भाषणस्य तत्र स्वरूपं पश्यन्तः नूनं प्रेरिताः भवन्ति। तावदहं दृश्याङ्कनकारेण नवीनकुमारेण सह नारायणदत्तमिश्रः, DT न्यूज़। क्रीडावार्तायां बर्मिंघम निकष क्रिकेट स्पर्धायाः अन्तिमे दिने इंग्लैंड दलं विरुध्य विजयाय भारतं निकटमस्ति। इंग्लैंड दलेन 8,600 धावनाङ्कानां लक्ष्यम् अनुसरता क्रीडनं समारब्धमासीत्। तावत् अत्रान्तरे 3 क्रीडकाः तदीयाः बहिः भूताः। एतेन सहैव एतद्वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् शुभं भूयात्।